अथ द्वाविंशतितमं दशकम् अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमे गुरोर्गिराकाननमेत्य दृष्टवान् सुधृष्टशिलां कुलटां मदाकुलाम् स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्यतया समारमन् अधर्मकारे दशमीभवन् पुनः दधौ भवन्नाम युते सुते रतिम् समृत्युकाले यमराजकिङ्करान् भयङ्करान् भिया पुरामनाक् त्वत्स्मृतिवासनाबलात् जुहावनारायणनामकम् सुतम् दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् अमुं च सम्पाश्य विकर्षतो भटान् विमुच्यते त्यारुरुधुर्बलादमे निवारितास्ते च भवज्जनैस्तदा पापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भोदण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशा इति प्रभो त्वत्पुरुषा बभाषिरे रे श्रुतिस्मृतिभ्यां विहिता पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति इति प्रभो त्वत्पुरुष बभाषिरे अनेन भोजन्म जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नामभयाकुलो हरेरिति प्रभो त्वत्पुरुष बभाषिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनम् दहत्यघौघान्महिमास्य तादृशः यथाग्निरेधांसि यथौषधम् गदान् इति प्रभो पुरुषा बभाषिरे इति रितैर्याम्य भटैरपासृते भवद्भटानाञ्च गणेतिरोहिते भवत् स्मृतिम् कञ्चन कालमाचरन् भवत्पदम् प्रापि भवद्भटैरसौ स्वकिङ्करा वेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न सदेव वातालयनाथ पाहि मा श्रीहरये नमः